नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। मायाकल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। श्रीगुरुभ्यो नमः। अज्ञानलक्षणं अस्माभिः विचार्यमाणम् आसीत्। अनादिभावत्वे सति ज्ञाननिवर्त्यत्वम् अज्ञानस्य लक्षणं चित्सुखाचार्यैः प्रदर्शितम्। तत्र क्रमेण अव्याप्तिः अतिव्याप्तिः असंभवश्च न्यायामृतकारैः प्रदर्शितः। अस्माभिः गतकक्ष्यायाम् अन्ततो गत्वा कः प्रश्नः दृष्टः इत्युक्ते असंभवदोषाक्षेपः कृतः, तस्य दोषस्य परिहारः कथं कर्तव्यः इति चिन्तनं चलति स्म। पश्यन्तु, असंभवः कथम् आक्षिप्तः आसीत् इत्युक्ते अज्ञाने कल्पितत्वम् अस्ति न वा? अज्ञाने कल्पितत्वम् अस्ति। तर्हि कल्पितत्वादेव अज्ञानस्य दोषजन्यधीमात्रशरीरत्वं वर्तते। दोषजन्यधीमात्रशरीरत्वं प्रतिभासमात्रशरीरत्वम् अज्ञानस्य वर्तते। तर्हि किं जातम् इत्युक्ते यद्यपि ज्ञाननिवर्त्यत्वम् अज्ञाने स्यात्, यद्यपि अभावविलक्षणत्वम् अज्ञाने स्यात्, तथापि प्रतिभासमात्रशरीरत्वं दोषजन्यधीमात्रशरीरत्वं वर्तते चेत् अनादित्वम् अज्ञानस्य वक्तुं न शक्यते। तर्हि सादित्वमेव आयाति, तर्हि कस्मिन्नपि अज्ञाने लक्षणसमन्वयो न भवति इति प्रश्नः आसीत्। समाधानं किमित्युक्ते कल्पितत्वं दोषजन्यधीमात्रशरीरत्वे वा सादित्वे वा प्रयोजकं न। सादित्वे अन्यदेव किञ्चित् प्रयोजकम् अचिरादेव ग्रन्थकारैर्वक्ष्यते। इत्युक्ते अन्य दोषजन्यधीमात्रशरीरत्वे किं तन्त्रमिति अधुनैव उच्यते, सादित्वे किं तन्त्रमिति पश्चादपि एकवारं प्रकारान्तरेण निरूपणं क्रियते एव। तत्र अस्माभिः किं चिन्तितं? चतुष्टयं प्रयोजकत्वेन चिन्तितं। प्रतिभासकल्पकसमानकालीनकल्पकवत्वं, सादिकल्पकवत्वं, विद्या अनिवृत्त्यप्रयुक्तनिवृत्तिप्रतियोगित्वं, प्रागभावप्रतियोगित्वं च। तत्र प्रतिभासकल्पकसमानकालीनकल्पकवत्वम् इति निरूपणावसरे मया इदम् उक्तम् आसीत्,
अविद्योपहितं चैतन्यं साक्षी तत्तु सर्वदापि वर्तते। तदुपरि एकः प्रश्नः आगतः। अज्ञानवादे अज्ञानप्रतीत्युपपत्तिः इति एकं प्रकरणं वर्तते। तत्र साक्षिणः अन्यादृशम् एव वर्णनं कृतमस्ति। तत्र किमस्ति इत्युक्ते अविद्यावृत्तिप्रतिबिम्बितचैतन्यं साक्षी अविद्यावृत्तिश्च कदाचित् भवति कदाचिन्न भवति अतः साक्षिणः अपि कादाचित्कत्वं वर्तते न वा। यदि अविद्योपहितचैतन्यं साक्षी इत्युच्यते तर्हि अविद्यायाः चैतन्यस्य च अनादित्वात् अविद्योपहितचैतन्यं सर्वदा वर्तते इति वक्तुं शक्येत। किन्तु अविद्यावृत्तिप्रतिबिम्बितचैतन्यं साक्षी इति साक्षात् ग्रन्थकारैर्लिखितं वर्तते। तर्हि साक्षी अपि सर्वदा न भवेत् खलु इति प्रश्नः आसीत्। मया तत् प्रकरणम् अवलोकितं वर्तते। अतः पूर्वोत्तरविरोधः इति प्रतीयते एव। यतोहि अत्र चन्द्रिकाकारैः अविद्योपहितचैतन्यम् इत्येव व्याख्यानं कृतम्। अग्रे तु अविद्यावृत्तिप्रतिबिम्बितचैतन्यम् इति व्याख्यानं क्रियते। किञ्च अस्मिन्नेव प्रकरणे पुनरपि साक्षिणः अस्थिरत्वम् इति तुष्यतु दुर्जनन्यायेन एकः कल्पः उक्तः अस्ति। अतः कथं पूर्वोत्तरग्रन्थसन्दर्भयोः विरोधपरिहारः इत्येतत् अहं गुरुचरणानां कृते पृच्छामि। इदानीं तु यथा चन्द्रिकायाम् अत्र पङ्क्तिसमन्वयः कृतः तदनुसारेण मया पङ्क्तिसमन्वयः कृतः। तथा च सादिकल्पकवत्वं विद्या अनिवृत्त्यप्रयुक्तनिवृत्तिप्रतियोगित्वं प्रागभावप्रतियोगित्वं वा तत्र दोषजन्यधीमात्रशरीरत्वे तन्त्रम् इति प्रकृते एतावदुक्तं न च तत् प्रकृते अस्ति। इत्युक्ते अविद्यायाम् एतत् सर्वं नास्ति। अविद्यायाः प्रागभावप्रतियोगित्वं नास्ति, अविद्यायाः सादिकल्पकवत्वं नास्ति, अविद्यायाः अविद्या अनिवृत्त्यप्रयुक्तनिवृत्तिप्रतियोगित्वं नास्ति। अतः अविद्यायाः दोषजन्यधीमात्रशरीरत्वं वा न आयाति, सादित्वं वा न आयाति। अविद्यायाः कल्पितत्वं तु अस्ति, सादित्वं नास्ति। तत्र इदं कारणं सादित्वे यत् प्रयोजकं तत् अविद्यायां नास्ति। एतावत्पर्यन्तम् अस्माभिः गतपाठे निरूपितम् आसीत्। इतः परं तस्यैव विचारस्य अनुवृत्तिः अद्य बहवः अनुमानप्रयोगाः प्रदर्शिताः सन्ति न्यायामृतकारैः असम्भवस्य उपपादनाय एव। इत्युक्ते यत्किञ्चिदेकं दलम् अज्ञाने नैव आगच्छति इति वक्तुमेव इदानीं प्रकृते अनादित्वम् अज्ञाने नास्ति इति न्यायामृतकारैर्निरूपणीयमस्ति। तेषां प्रथमः प्रकारः कः आसीत्? कल्पितत्वेन हेतुना सादित्वं साधयितुं शक्यते। अज्ञाने कल्पितत्वम् अस्ति अतः सादित्वम् आयाति, अतः अनादित्वघटितं लक्षणम् अज्ञाने कुत्रापि न समन्वेति इति कृत्वा असम्भवः। तस्य समाधानं जातम्। इतः परम् अनुमानेन प्रकारान्तरेण अनुमानप्रमाणेन सादित्वं साधयितुम् इच्छन्ति। पश्यन्तु, एतादृशः अनुमानप्रयोगो वर्तते। आदौ विचारं निरूपयामि, पश्चात् पङ्क्तिसमन्वयार्थं यत्नं कुर्मः। अविद्या सादिः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वा शुक्तिरूप्यवत् इति एकः अनुमानप्रयोगः। अविद्यां पक्षीकृत्य सादित्वं साध्यते। हेतुः कः? ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वम् इति। कुत्र व्याप्तिः गृहीता? रूप्ये, शुक्तिरूप्ये सादित्वं वर्तते, ज्ञाननिवर्त्यत्वम् अपि वर्तते, अभावविलक्षणत्वम् अपि वर्तते। अतः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वात् इति हेतुनिर्देशः कृतः खलु। रूप्ये अयं हेतुर्वर्तते।
रूप्यस्य सादित्वम् अपि वर्तते, तथा च यत्र यत्र ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वं रूप्ये तत्र तत्र सादित्वम् इति व्याप्तिः गृहीता। अयञ्च हेतुः अविद्यायामपि वर्तते। अविद्यायाः ज्ञाननिवर्त्यत्वम् अपि वर्तते, अभावविलक्षणत्वम् अपि वर्तते। तर्हि अविद्यायां हेतुरस्ति, पक्षे अविद्यायां हेतुः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वम् अस्ति। तर्हि अविद्यायाः सादित्वम् अनेन अनुमानेन साधयितुं शक्यते। अविद्या सादिः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वात् शुक्तिरूप्यवत् इति अनुमानप्रयोगः पूर्वपक्षिणां। तथा च आशयः कः इत्युक्ते अविद्यायां सादित्वं सिद्ध्यति चेत् पुनरपि लक्षणस्य असम्भवः भवति, कुत्रापि समन्वयो न भवति इति आशयेन अयम् अनुमानप्रयोगः प्रदर्शितः अस्ति। तत्र अस्मिन् अनुमानप्रयोगे दोषत्रयं हेत्वाभासत्रयं सिद्धिकारैः प्रदर्श्यते। सम्यक् अनुमानप्रयोगं स्मरन्तु अथवा लिखित्वा स्थापयन्तु। पंक्तौ अस्त्येव अनुमानप्रयोगः, किन्तु अहं यथा विषकलिततया पक्षसाध्यादीनां निर्देशं कृतवान् तथा पंक्तौ न भवति। पंक्तौ सर्वं समस्तं पदं भवति, अनुमानप्रयोगस्तु इत्थं विवक्षितः अस्ति। अविद्या सादिः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वात् शुक्तिरूप्यवत् इदं पूर्वपक्षिणाम् अनुमानम्। तत्र दोषाः प्रदर्श्यन्ते सिद्धिकारैः। प्रथमः दोषः आगमबाधः। साध्याभावः प्रमाणान्तरेण निश्चितो वर्तते। साध्याभाववत् पक्षो बाधः इति बाधस्य स्वरूपम् अस्माभिः ज्ञायते। प्रकृते किं जातम्? अविद्यायाः सादित्वं साधयितुम् अनुमानं प्रयुक्तं, किन्तु अविद्यायाः अनादित्वं श्रुत्या एव सिद्धम् अस्ति। का सा श्रुतिः अविद्यायाः अनादित्वं साधयति इत्युक्ते अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः इत्यादि श्वेताश्वतर उपनिषदि विद्यमाना श्रुतिः वर्तते। अजाम् एकाम् इति निर्देशो वर्तते। इयं माया इदम् अज्ञानं न जायते इति अजम् इति तत्र व्यपदेशः वर्तते। अन्या का श्रुतिः वर्तते इत्युक्ते अनादिमायया सुप्तः यदा जीवः प्रबुध्यते। अत्र एकं ज्ञातव्यम्। इत्युक्ते प्रसङ्गात् वदामि। अनादिमायया सुप्तः यदा जीवः प्रबुध्यते अजम् अनिद्रम् अस्वप्नम् अद्वैतं बुध्यते तदा इति इयं गौडपादाचार्याणां कारिका। वेदान्तिनाम् अद्वैतिनां दृष्ट्या इयं गौडपादाचार्यैः विरचिता कारिका, किन्तु मध्वाचार्य अनुसारिणां मते तु इयं श्रुतिः इति स्मरन्तु। तैः गौडपादकारिका इति पौरुषेयग्रन्थत्वेन नाङ्गीकृता वर्तते। तेषां मते कारिकाः याः अस्माभिः गौडपादाचार्य विरचितत्वेन स्वीकृताः ताः सर्वाः कारिकाः श्रुतित्वेन स्वीक्रियन्ते इति विशेषः अस्ति। अतः अनादिमायया इति तन्मतरीत्या श्रुतिरेव। तर्हि तत्रापि अनादित्वं मायायाः उक्तं। तर्हि भवदुक्त अनुमाने आगमबाधो भवति इति प्रथमो दोषः। पश्यन्तु, इदानीं पङ्क्तिं पठामि, समन्वयो भवति। दोषद्वयम् इतोपि अस्ति, तद् पश्यामः अनन्तरम्। ज्ञाननिवर्त्यत्व समानाधिकरण अभावविलक्षणत्वेन अविद्यायाः सादित्व साधने इत्युक्ते एतावत्पर्यन्तम् अनुमानप्रयोगस्य अंशः विवक्षितः इति। ज्ञाननिवर्त्यत्व समानाधिकरण अभावविलक्षणत्वं हेतुः। ज्ञाननिवर्त्यत्व समानाधिकरण अभावविलक्षणत्वम् इत्युक्ते ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वम् इति। अनेन किं साधयितुम् इष्यते? अविद्यायाः सादित्व साधने। अविद्या सादिः इति साधने अजामेकाम् अनादिमायया इत्यादि शास्त्रविरोधो भवति इत्युक्ते आगमबाधः इत्यर्थः। किञ्च द्वितीयः दोषः सत्प्रतिपक्षोऽपि। भवता उच्यते अविद्या सादिः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वात्। अहं वदामि अविद्या अनादिः ज्ञाननिवर्त्यत्वे सति भावविलक्षणत्वात्। इदानीम् अस्माकं रीत्या भावाभावविलक्षणत्वम् अविद्यायां वर्तते खलु। भवान् रूप्यं दृष्टान्तीकृत्य
ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वेन हेतुना साधित्वं साधयितुम् इच्छति। अहं तु तत्र सत्प्रतिपक्षं करोमि। अविद्या अनादिः ज्ञाननिवर्त्यत्वे सति भावविलक्षणत्वात् ज्ञानप्रागभाववत्। इदानीं पुनः ज्ञानप्रागभाववत् इति वक्तुं न शक्यते चेत् ज्ञानजन्यकार्यप्रागभाववत्, किन्तु कथञ्चित् ज्ञाननिवर्त्यत्वं भावविलक्षणत्वं च तस्मिन् प्रागभावे वर्तते, अनादित्वम् अपि वर्तते। तर्हि तेनैव हेतुना अविद्यायामपि अनादित्वं साधयितुं शक्यते इति सत्प्रतिपक्षानुमानं क्रियते। तदेव अग्रिमपङ्क्तौ वर्तते। अनादित्वसाधकेन ज्ञाननिवर्त्यत्वे सति भावविलक्षणत्वेन सत्प्रतिपक्षश्च इति द्वितीयो दोषः। तृतीयः दोषः भावत्वस्य उपाधित्वञ्च इति तृतीयो दोषः। भावत्वं पूर्वपक्षिभिः उक्ते अनुमाने भावत्वम् उपाधिः। भावत्वम् उपाधिः कोऽर्थः? रूप्ये दृष्टान्ते भावत्वं वर्तते, पक्षे अविद्यायां भावत्वं न वर्तते। कदाचित् कश्चित् धर्मः उपाधित्वेन आशङ्क्यते चेत् किं प्रथमतः कर्तव्यम् इत्युक्ते सः धर्मः दृष्टान्ते अस्ति न वा इति परिशीलनीयम्। यो धर्मः दृष्टान्ते वर्तते पक्षे नास्ति, प्रायः सः उपाधित्वेन उद्भावयितुं शक्यते। तत्र कारणम् इदमेव। उपाधेः साध्यव्यापकत्वे सति साधन अव्यापकत्वं ग्राह्यम्। तर्हि उपाधेः साध्यव्यापकत्वं दृष्टान्त अन्तर्भावेण उच्यते। उपाधेः साधन अव्यापकत्वं तु पक्षान्तर्भावेण निरूप्यते इति कृत्वा इदम् एकं बेसिक् स्टेप्। कश्चित् धर्मः उपाधिरित्युक्ते सः दृष्टान्ते अस्ति न वा इति प्रथमं चिन्तनीयं। दृष्टान्ते अस्ति, दृष्टान्ते साध्यमपि अस्ति, तर्हि यत्र साध्यं तत्र उपाधिः इति यदि सम्यक् व्याप्तिः वर्णयितुं शक्यते तर्हि उपाधिः साध्यव्यापकः। उपाधेः साध्यव्यापकत्वं दृष्टान्त अन्तर्भावेण लभ्यते। एवमेव पक्षे हेतुः साधनं तु वर्तते, किन्तु तत्र उपाधिर्नास्ति चेत् यत्र पक्षे साधनं तत्र उपाधिर्नास्ति इति कृत्वा उपाधेः साधनव्यापकत्वं नास्ति, उपाधेः साधन अव्यापकत्वं वर्तते। तर्हि साधन अव्यापकत्वं पक्षान्तर्भावेण वक्तव्यं, साध्यव्यापकत्वं दृष्टान्तान्तर्भावेण वक्तव्यम्। अतः प्रथमतः भावत्वम् उपाधिरित्युक्ते किं चिन्तनीयं? दृष्टान्ते अस्ति, पक्षे नास्ति इति प्रथमं निश्चयः कर्तव्यः अस्ति। पश्यन्तु, रूप्यम् अनुमानप्रयोगः पुनः स्मर्तव्यः। अनुमानप्रयोगं विस्मरन्ति चेत् तत्र क्लेशः एव। अविद्या सादिः ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वात् शुक्तिरूप्यवत् इति अनुमानप्रयोगः वर्तते। तत्र भावत्वम् उपाधिः इत्युक्ते दृष्टान्ते साध्यव्यापकत्वं ग्राह्यं। रूप्ये साध्यव्यापकत्वम् अस्ति, रूप्ये सादित्वं वर्तते, साध्यं वर्तते, तत्र भावत्वं च वर्तते। तर्हि यत्र रूप्ये साध्यं सादित्वं तत्र उपाधिः भावत्वं, तर्हि उपाधौ साध्यव्यापकत्वम् आगतं, भावत्वे साध्यव्यापकत्वम् आगतम् इति जातम्। इतः परं पक्षे उपाधिर्नास्ति, हेतुस्तु वर्तते इति निरूपणीयं। पक्षः कः? अविद्या। पक्षे अविद्यायां भावत्वं नास्ति, किन्तु तत्र साधनं वर्तते। तर्हि यत्र पक्षे साधनं, साधनं किं? हेतुः। ज्ञाननिवर्त्यत्वे सति अभावविलक्षणत्वं तत्र वर्तते, अविद्यायां वर्तते। तत्र उपाधिर्नास्ति, तर्हि उपाधेः साधन अव्यापकत्वम् आगतम्। तर्हि किं जातं? दृष्टान्ते आचार्य शुक्तिरूप्य भावत्वम् अस्ति वा? शुक्तिरूप्यं भावः न वा? शुक्तिरूप्यम् अभावो वा भावो वा? भावरूपम् इति अहं चिन्तयामि। शुक्तिरूप्यमपि भावं कथं कथितुं? न भावरूपं खलु। कथं प्रतीयते? नास्ति इति प्रतीयते वा? अभावस्य प्रतीतिः कथं? घटो नास्ति इति अभावस्य प्रतीतिः, भविष्यति इति प्रतीतिः, नष्टः इति प्रतीतिः, अथवा न इति प्रतीतिः। अभावस्य तथा खलु प्रतीतिः। तत्र रजतं वर्तते इत्येव प्रतीतिः। रूप्यस्य भावत्वमेव, तत्र क्लेशो नास्ति।
तर्हि किं जातं भावत्वे साध्यव्यापकत्वं गृहीतं साधन अव्यापकत्वं गृहीतम् अतः किम् अयं हेतुः इदं भावत्वम् उपाधिर्भवति अयं हेतुः सोपाधिकत्वाद् व्याप्यत्वः सिद्धः तर्हि दोषत्रयं वर्तते पूर्वपक्षिणाम् अनुमाने आगमबाधः सत्प्रतिपक्षः सोपाधिकत्वञ्च इति पूर्वपक्षिणाम् अनुमानं तत्र खण्डयितुं शक्यते पश्यन्तु वस्तुतः पङ्क्तिद्वयमेव एतावता जातं ज्ञाननिवर्त्यत्वसमानाधिकरण अभावविलक्षणत्वेन अविद्यायाः सादित्वसाधने अजामेकाम् अनादिमायया इत्यादि शास्त्रविरोधः अनादित्वसाधकेन ज्ञाननिवर्त्यत्वे सति भावविलक्षणत्वेन सत्प्रतिपक्षश्च भावत्वस्य उपाधित्वञ्च अयमेकः विचारः जातः पुनः संपूर्ण जगति एकम एव वस्तु अविद्या भाव रूपम अस्ति कोऽपि अपरम वस्तु भाव रूपम नास्ति न अविद्या अपि भावरूपा नास्ति खलु भावाभावविलक्षणा एव भाव रूप में अभाव विलक्षण भाव अभाव विलक्षण तदेव भावत्वम् अपि नास्ति अभावत्वम् अपि नास्ति अविद्यायाम् एकम अविद्यायां केवला इति अस्ति अन्यं किमपि वस्तु इदानीम् अविद्या यत्र परिणाम्युपादानकारणं तत्रापि इदं लक्षणम् अन्वेति चेत् कोऽपि क्लेशो नास्ति तर्हि शुक्तिरूपे अविद्या अविद्यायाः परिणामम् एव शुक्तिरूप्यं तत्र भावरूपत्वं भावभावविलक्षणत्वं तु नास्ति वस्तुतः वक्तव्यमेव तदर्थम् आविद्यकरजतोत्पत्तिप्रकरणे निरूपणमस्ति अनिर्वचनीयत्वम् इति पदस्यैव अर्थः सदसद्भ्याम् अनिर्वचनीयं निरवयवत्वाभ्याम् अनिर्वचनीयं भावत्व अभावत्वाभ्याम् अनिर्वचनीयम् इदमेव लक्षणम् तर्हि अत्र तु शुक्तिरूप्य भावत्वम् अंगीकृतं भाव अभाव यदा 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 अन्यैः सह चर्चा चलति तदानीं सर्वतन्त्र सिद्धान्तः एव स्वीकर्तव्यः इति नियमः स्वकीय गोष्ठौ इदं वक्तुं शक्यते किन्तु तेषां मते तु शुक्तिरूप्यः अलीकः अस्ति अस्तु अतः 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 तदपि न वक्तव्यं मदीयमते यदस्ति तदपि न वक्तव्यं मध्यस्थानां नैयायिकानां मते का प्रतीतिः इति स्वीकृत्य चर्चा कर्तव्या तैः तदीयं स्वकीयं मतं यावत्पर्यन्तं न उपपाद्यते तावत्पर्यन्तं सर्वत्रापि शुक्तिरूप्यम् अलीकम् इति उक्त्वा गन्तुं न शक्यते तत् खण्डनार्थमपि असदन्यथाख्यातिभङ्गः इति एकं प्रकरणमस्ति प्रथमे परिच्छेदे एव अस्माकं मते शुक्तिरूप्यं भाव अभाव विलक्षणम् अस्ति उत भाव रूपम् अस्ति इदानीं तु भावरूपम् इति स्वीक्रियतां प्रतीत्यनुसारेण व्यवहारश्चेत् भाव रूपम देयर इज कंफ्यूजन भाव अस्ति उत भाव अभाव विलक्षण अस्ति यत् अस्ति इति प्रतीयते तद् भावरूपम् इति स्वीक्रियताम् इदानीं पश्यन्तु पूर्वमेव अस्मिन्नेव प्रकरणे इदम् उपपादितं किल अविद्यायाः भावाभावविलक्षणत्वं वर्तते चेत् सा अविद्या भावस्याप्युपादानम् अभावस्याप्युपादानम् इति उक्तं खलु तर्हि इदानीं तु शुक्तिरूप्यं भावरूपम् इति स्वीकृत्यैव चर्चा चलति इदानीं शुक्तिरूप्यस्य अभावरूपत्वम् अस्ति वा इति कः प्रश्नः प्राकेव पूर्वतनं पुटं पश्यन्तु किमासीत् अभावोपादानकत्वम् अविद्यायां कथं स्यात् इति प्रश्नः अनिर्वचनीयः अभावः यत्र उत्पद्यते तत्रापि उपादानकारणम् अविद्या इति वक्तव्यं किन्तु अविद्या भावरूपा चेत् अभावं प्रति कथम् उपादानम् इति प्रश्नः तस्य उत्तरं किमुक्तम् अनादिभावत्वे सति इत्यत्र भावत्वम् अभावविलक्षणत्वं सूचयितुं वर्तते वस्तुतस्तु अविद्या भावरूपा अपि न अभावरूपा अपि न भावाभावविलक्षणा तर्हि भावाभावविलक्षणा अविद्या भावस्याप्युपादानम् अभावस्याप्युपादानम् इत्येव खलु उक्तं तर्हि शुक्तिरूप्यं भावरूपम् इत्येव स्वीकृत्य गम्यते शुक्तिरूप्यं भावरूपम् इत्यत्र कः क्लेशः शुक्तिरूप्यम् अविद्यायाः परिणामम् अस्ति तर्हि तस्मिन् भावरूपत्वं मीन्स् भावभावविलक्षणत्वम् अस्य प्रश्नस्यापि उत्तरं जातमेव आचार्याः पश्यन्तु उपादानोपादेययोः अत्यन्तसाजात्यं मास्तु इत्येव खलु
यत्किञ्चित् साजात्यमस्ति चेत् पर्याप्तं। भावाभावविलक्षणा अविद्या भावस्य शुक्तिरूप्यस्य उपादानं। समानो धर्मः कः इत्युक्ते मिथ्यात्वं समानो धर्मः। एवमेव भावाभावविलक्षणम् अज्ञानम् अभावस्याप्युपादानं। समानो धर्मः कः इत्युक्ते मिथ्यात्वं। क्लेशः नास्ति खलु। भावाभावविलक्षणम् अज्ञानं भावस्य शुक्तिरूप्यस्य उपादानम् इत्युक्ते कोऽपि क्लेशो नास्ति। हाँ, तत्र तु प्रतिपादनं कृतं यत् अविद्यायां भावरूपे अपि समानधर्मः एकः अस्ति अभावविलक्षणत्वं। भाववस्तूनि न न न भावरूपा इति मास्तु, भावविलक्षणा इत्येव खलु। अविद्या भावविलक्षणा एव। भावविलक्षण तस्मिन् अभावविलक्षणता अस्ति, भावरूपपदार्थे अपि अभावविलक्षणता अस्ति, एकः साजात्यः धर्मः अस्ति, तु उपादान उपादेय भावः किञ्चित् साजात्यमस्ति चेत् पर्याप्तम्। किन्तु मम प्रश्नः आसीत् यत् शुक्तिरूपे भावत्वम् इति कथं न भवन्तः एतावत् नैयायिकमतरीत्या चिन्तयन्तु। घटपटादयः भावपदार्थाः न वा? हाँ, भावपदार्थः। हाँ, किन्तु केवलं तर्केण वक्तव्यं चेत् अहम् इदं वदामि, घटोऽपि अभावः भवितुमर्हति। पश्यन्तु, घटाभावाभावः घटः, सम्यक् न वा? सम्यक्। तर्हि इदानीम् इयं परिभाषा नैयायिकानां वर्तते इति कृत्वा किम् अभाव अभावस्य भावरूपत्वं तैः स्वीक्रियते। घटस्य यः अभावः तस्य यः अभावः सः प्रतियोगिरूपः। तर्हि घटाभावाभावः घटः। तर्हि इदानीं घटः अभावः इति व्यवह्रियते वा? यद्यपि किञ्चित् लाजिक् उपयुज्य अभावत्वं घटे आनेतुं शक्यते, तथापि घटः अभावः इति न उच्यते खलु। तत् केवलं नाम वाग्व्यवहारमात्रम्। अस्ति इति प्रतीयते वा नास्ति इति प्रतीयते वा? अस्ति इत्येव प्रतीयते। तर्हि भावरूपत्वं स्वीकर्तव्यम्। एवमेव रूप्यस्यापि। हाँ, इदानीं प्रकृते अपि समीचीनः प्रश्नः अस्ति। किमित्युक्ते भवता उच्यते अविद्यायां भावरूपत्वं किं भावविलक्षणत्वं वर्तते, अभावविलक्षणत्वं च वर्तते। इदं कथम् उपपद्यते इति प्रश्नः। यदि अविद्या अभावविलक्षणा तर्हि तस्यां भावत्वं भवेत्। यदि अविद्या भावविलक्षणा तर्हि तस्याम् अभावत्वं भवेत्। उभयवैलक्षण्यम् एकस्मिन् पदार्थे कथं भवितुम् अर्हति? एकस्याम् एव अविद्यायां भाववैलक्षण्यम् अभाववैलक्षण्यं च कथं भवितुम् अर्हति इति प्रश्नः। अग्रिमः प्रश्नः अयमेव। एकस्मिन्नेव वस्तुनि भाववैलक्षण्यम् अपि वर्तते, अभाववैलक्षण्यम् अपि वर्तते इति कथम्? यदि भावत्वं वर्तते तर्हि अभावत्वं न भवेत्, यदि अभावत्वं वर्तते तर्हि भावत्वं न भवेत्। भावत्वम् अपि नास्ति, अभावत्वम् अपि नास्ति अविद्यायाम् इति कथं वक्तुं शक्यते इति अग्रिमः प्रश्नः। तत्रोच्यते वस्तुतः एतादृशी शैली प्रथमे मिथ्यात्वे अस्माकं परिचिता एव। कस्मिंश्चित् वस्तुनि सत्त्वम् अपि नास्ति, असत्त्वम् अपि नास्ति इति कथम् इति प्रश्नः आसीत्। सत्त्वं नास्ति चेत् अवश्यम् असत्त्वेन भवितव्यम्, असत्त्वं नास्ति चेत् अवश्यं सत्त्वेन भवितव्यम्, सत्त्वम् अपि नास्ति असत्त्वम् अपि नास्ति इति कथम् इति प्रश्नः आसीत्। तत्र या रीतिः अनुसृता सा एव रीतिः इहापि अनुस्रियते। अत्रापि समानः प्रश्नः। भावत्वं नास्ति चेत् अभावत्वं भवेत्, अभावत्वं नास्ति चेत् भावत्वं भवेत्। भवता उक्तं भावत्वम् अपि नास्ति अभावत्वमपि नास्ति, तत् कथम् इति प्रश्नः। उत्तरं सरलम्। अनयोः परस्परविरह रूपत्वं नास्ति। भावत्व अभावत्वयोः परस्परविरह रूपत्वं नास्ति, परस्परविरह व्यापकत्वम् अपि नास्ति। किं तर्हि वर्तते? परस्परविरह व्याप्यत्वं वर्तते। किन्तु परस्परविरह व्याप्यत्वं वर्तते चेत् कोऽपि दोषः न प्रसज्यते। इत्येतत् यथा प्रथमे मिथ्यात्वे निरूपितं तद्वत् अत्रापि निरूप्यते। पश्यन्तु, किञ्चित् कारणं वक्तव्यं। भावत्वं नास्ति अभावत्वं च नास्ति इत्यत्र कारणं किमपि अस्ति वा? कारणम् अस्ति। तद्
वदामि अहं, ग्रन्थे एव आयाति। आदौ किं ज्ञातव्यं? भावत्व अभावत्वयोः परस्परविरहरूपत्वं नास्ति इति निरूपणीयम्। परस्परविरहरूपत्वं स्यात् इत्यस्य कोऽर्थः? भावत्वं नाम अभावत्व अभावः, अभावत्वं नाम भावत्व अभावः इति यदि स्यात् तर्हि भावत्व अभावत्वयोः परस्पर विरह रूपत्वं स्यात्। तदानीं किं वक्तव्यं? भावत्वं यदि नास्ति तर्हि अभावत्वं भवेत्, अभावत्वं यदि नास्ति तर्हि भावत्वं भवेत्। अयं प्रश्नः कदा कर्तुं शक्यते? यदि भावत्व अभावत्वयोः परस्पर विरह रूपत्वं भवति। किन्तु अस्माभिः भावत्व अभावत्वयोः परस्पर विरह रूपत्वं न अङ्गीक्रियते। कुतः इति कारणम् अधुना किञ्चित् कालानन्तरमेव उच्यते। एवमेव परस्पर विरह व्यापकत्वम् अपि नाङ्गीक्रियते। यथा सत्त्वासत्त्वयोः परस्पर विरह व्यापकत्वं नाङ्गीक्रियते, तद्वत् भावत्व अभावत्वयोः परस्पर विरह व्यापकत्वं नाङ्गीक्रियते। इदानीं परस्पर विरह व्यापकत्वं कथं वक्तव्यं? भावत्व अभावत्वयोः परस्पर विरह व्यापकत्वं, विरहस्य व्याप्यत्वं, भावत्व अभावत्वयोः व्यापकत्वम् इति कथं सरलया शैल्या वक्तव्यम् इत्युक्ते, यत्र भावत्वं नास्ति तत्र अभावत्वं वर्तते। यत्र भावत्वं नास्ति तत्र अभावत्वं वर्तते, यत्र अभावत्वं नास्ति तत्र भावत्वं वर्तते इति व्याप्तिद्वयं यदि समीचीनं तर्हि भावत्व अभावत्वयोः परस्पर विरह व्यापकत्वम् आयाति। यत्र भावत्वं नास्ति तत्र अभावत्वं वर्तते, यत्र अभावत्वं नास्ति तत्र भावत्वं वर्तते इति व्याप्तिद्वयं समीचीनं चेत् परस्पर विरह व्यापकत्वं भावत्व अभावत्वयोः आयाति। किन्तु इदं व्याप्तिद्वयमपि समीचीनं न। कुत्र व्यभिचारः इत्युक्ते पश्यतु, अविद्यायामेव व्यभिचारः वर्तते। यत्र भावत्वं नास्ति, कुत्र? अविद्यायां। तत्र अभावत्वं वर्तते वा? न, तत्र अभावत्वमपि नास्ति। एवमेव यत्र अभावत्वं नास्ति, कुत्र? अविद्यायां। तत्र भावत्वं वर्तते वा? न, तत्र भावत्वमपि नास्ति। अतः भावत्व अभावत्वयोः परस्पर विरह व्यापकत्वं नास्ति। किं तर्हि अस्ति? परस्पर विरह व्याप्यत्वं तु अस्ति, तावता दोषः न भवति इति वक्तव्यम्। इदानीं पश्यन्तु, सम्यक् वाक्यं शृण्वन्तु। भावत्व अभावत्वयोः परस्पर विरह व्याप्यत्वम् इत्युक्ते विरहस्य अभावस्य व्यापकत्वं भवति, भावत्वस्य अभावत्वस्य च व्याप्यत्वं भवति। इत्युक्ते आदौ निर्देशः कर्तव्यः। तर्हि यत्र भावत्वं वर्तते तत्र अभावत्वं नास्ति, यत्र अभावत्वं वर्तते तत्र भावत्वं नास्ति। इदं तु समीचीनं। यत्र भावत्वं वर्तते घटपटादौ तत्र अभावत्वं नास्ति इति सम्यक्। यत्र अभावत्वं वर्तते घटाभावे तत्र भावत्वं नास्ति। एतादृशं व्याप्तिद्वयं समीचीनम्। अतः किं जातं? भावत्व अभावत्वयोः परस्पर विरह व्याप्यत्वं वर्तते। पश्यन्तु, भावत्व अभावत्वयोर्विरोधो वर्तते, किन्तु किमर्थं विरोधः इति सम्यक् ज्ञातव्यं। परस्पर विरह रूपत्वं वर्तते इति कृत्वा विरोधो न, परस्पर विरह व्यापकत्वं वर्तते इति कृत्वा विरोधो न। यदि विरोधः वक्तव्यः तर्हि परस्पर विरह व्याप्यत्वम् अस्ति इति कृत्वा इति वक्तव्यं। किन्तु परस्पर विरह व्याप्यत्वम् अस्ति चेत् कोऽपि क्लेशो नास्ति। तस्य प्रथमे मिथ्यात्वे यत् उदाहरणम् उक्तं तदेव अत्रापि उच्यते। किमित्युक्ते, यत्र अश्वत्वं नास्ति, यत्र अश्वत्वं वर्तते तत्र गोत्वं नास्ति, यत्र गोत्वं वर्तते तत्र अश्वत्वम् अपि नास्ति। उष्ट्रादौ तु गोत्वम् अपि नास्ति, अश्वत्वमपि नास्ति। तद्वत् प्रकृतेपि तथा। यत्र भावत्वं वर्तते घटे तत्र अभावत्वं नास्ति, यत्र अभावत्वं वर्तते घटाभावे तत्र भावत्वं नास्ति। अविद्यायां भावत्वमपि नास्ति, अभावत्वमपि नास्ति। कोऽपि क्लेशः अस्ति वा?
कोऽपि क्लेशो नास्ति। क्लेशः कदा स्यात्? यदि भावत्व अभावत्वयोः परस्पर विरहरूपत्वं यदि स्यात्, यदि भावत्व अभावत्वयोः परस्पर विरह व्यापकत्वं स्यात्, तर्हि अविद्यायां भावत्वम् अपि नास्ति अभावत्वम् अपि नास्ति इति वक्तुं न शक्येत। किन्तु तथा न, अविद्यायां भावत्वम् अपि नास्ति अभावत्वम् अपि नास्ति इति वक्तुं शक्यते। सम्यक्। अयम् एकः प्रश्नः आचार्यं पुनरपि पृच्छामि। अत्र भावत्व अभावत्व तेषाम् अन्तर्गते सत्वम असत्वम आयाति न वा? मीन्स भावत्व अंतर्गते आत्मगत सत्वम आयाति न वा? अभावस्य अंतर्गते असत्वम आयाति न वा? अहं वदामि। इदानीं तु सत्वं नाम अबाध्यत्वम्, असत्वं नाम क्वचिदप्युपाधौ सत्वेन प्रतीत्यनर्हत्वम् इति खलु। अतः लक्षणमेव अन्यत्। भावत्वम् इत्युक्ते अस्ति इति प्रतीति विषयत्वम्, अभावत्वम् इत्युक्ते नास्ति इति प्रतीति विषयत्वम्। भावत्वम् इज इक्वल टू सत्वम् इति मास्तु। But whether sattvam comes within that purview of bhavatvam or not? न परिभाषा अन्या। इदानीं परिभाषा डेफिनेशन अन्यत्। भवतां तत्र वीडियो स्टक् जातं, सम्यक् न श्रूयते। किमपि उक्तं चेत् न श्रुतं मया। मया श्रुतं, सम्यक् श्रुतम्। एवम् एवं। तर्हि पश्यन्तु, इदानीं केवलम् इदं निरूपणीयम्, अविद्यायां भावत्वं नास्ति अभावत्वं च नास्ति इत्यत्र कापि युक्तिरस्ति वा? युक्तिरस्ति। अविद्यायां भावत्वं नास्ति। कुतः इत्युक्ते विनाशी भावस्य साधित्व नियमो वर्तते। यः विनाशी भावः सः साधिः इति नियमः वर्तते। सम्यक्। अविद्यायास्तु अनादित्वं श्रुतिसिद्धं वर्तते। अस्तु, तर्हि अविद्यायाः अभावत्वं कुतो नास्ति? उपादानत्वं वक्तव्यं खलु। अतः अभावत्वम् अपि स्वीकर्तुं न शक्यते। अभावस्य उपादानत्वं न सम्भवति इति कृत्वा अविद्यायाश्च उपादानत्वं वक्तव्यं। तदपि श्रुत्या एव उक्तं, मायां तु प्रकृतिं विद्यात् इति श्रुत्या मायायाः उपादानत्वम् उक्तम्। अनादिमायया इत्यादि शास्त्रेण मायायाः अनादित्वम् उक्तम्। तर्हि श्रुत्यर्थापत्या इदं लभ्यते, भावत्वं नास्ति अभावत्वं च नास्ति इति। पश्यन्तु, तर्हि अयं विचारः अस्ति। पुनरपि पङ्क्तिद्वयं किं जातम् इत्युक्ते, इदं पूर्वमेव विस्तरेण निरूपितम् इति कृत्वा सिद्धिकारैः पुनः विस्तरः न क्रियते, किन्तु एकत्र पङ्क्तौ शोधनम् अस्ति। अहं यथा पठामि तथा कृपया परिष्कुर्वन्तु। न च इति तत्र पङ्क्तिरारभ्यते। न च अभावविलक्षण अविद्यादौ भावविलक्षणत्वम् असम्भवी परस्परविरोधात् इति वाच्यं। न च वाच्यमिति अनन्तरम् अन्वयं कुर्वन्तु। प्रथमं प्रश्नः कः? अभावविलक्षण अविद्यादौ भावविलक्षणत्वं न सम्भवति। कुतः? परस्परविरोधात् इति प्रश्नः। सिद्धान्तः इति न च वाच्यम्। कुतः? भावत्व अभावत्वयोर्बाधकसत्त्वेन तृतीयप्रकारत्वसिद्धौ इति अस्ति। भावत्वे, अविद्यायाः भावत्वे अपि किञ्चित् बाधकं वर्तते, अविद्यायाः अभावत्वे अपि किञ्चित् बाधकं वर्तते। बाधकं किमिति मया उक्तं। श्रुत्या अनादित्वमस्ति इत्यपि उक्तम्, उपादानत्वमपि अस्ति इति उक्तं। तर्हि उपादानत्वनिर्वाहार्थम् अभावत्वं स्वीकर्तुं न शक्यते। विनाशि भावस्य साधित्वम् आयाति इति कृत्वा अविद्यायाः विनाशो भवति इत्यपि श्रुत्या उक्तं। भूयश्चान्ते विश्वमायानिवृत्तिः इत्यादि श्रुतिः वर्तते। तर्हि अविद्यायाः विनाशित्वं वर्तते, अविद्यायाः उपादानत्वं वर्तते, अविद्यायाम् अनादित्वं वर्तते। तर्हि एतत् सर्वम् उपपादनीयं चेत् अविद्यायां भावाभाववैलक्षण्यम् अवश्यं स्वीकर्तव्यं। भावत्वे अभावत्वे च बाधकं वर्तते। भावत्व अभावत्वयोर्बाधकसत्त्वेन तृतीयप्रकारत्वसिद्धौ अत्र पङ्क्तिः शोधनीया अस्ति। परस्परविरहरूपत्व परस्परविरहव्यापकत्वरूपविरोध असिद्धेः इति भवेत्।
केवलं परस्परविरह व्यापकत्वरूपविरोधा सिद्धेः इति केषुचित् पुस्तकेषु अस्ति। तत्र इतोपि एकः अंशः योजनीयः। परस्परविरहरूपत्व परस्परविरहव्यापकत्वरूपविरोधा सिद्धेः इति। परस्परविरह व्याप्यत्वरूपस्तु विरोधः न एकविरहेण अपरमाक्षिपति। न हि गोत्वविरहः अश्वत्वमाक्षिपति इति उक्तम्। गोत्वं नास्ति चेत् अश्वत्वम् आयाति इति कोऽपि नियमः अस्ति वा? न, गोत्वमपि नास्ति अश्वत्वमपि नास्ति उष्ट्रादौ। तद्वत् भावत्वमपि नास्ति अभावत्वमपि नास्ति अविद्यायाम् इति सम्यक् उपपादयितुं शक्यते। विस्तरस्तु प्रथममिथ्यात्वे द्रष्टव्यः। इतः परम् इदमनुमानं जातम्। इतः परं ज्ञाननिवर्त्यत्वं मास्तु इति। एतावत्पर्यन्तम् अनादित्वं मास्तु सादित्वम् अनुमानेन साधयितुं प्रयत्नः कृतः। इतः परम् अन्यः एकः अनुमानप्रयोगः यत्र ज्ञाननिवर्त्यत्वं मास्तु अज्ञानस्य अनिवर्त्यत्वं भवतु। इदानीम् अज्ञानस्य अनिवर्त्यत्वं चेदपि पुनः असम्भवः एव। ज्ञाननिवर्त्यत्वं न आयाति अनिवर्त्यत्वात् इति तदर्थम् अन्यः अनुमानप्रयोगः क्रियते। अत्रापि सिद्धिकारैः केचन दोषाः प्रदर्श्यन्ते। पश्यन्तु, अनुमानप्रयोगः कः? अज्ञानम् अनिवर्त्यम् अनादित्वे सति अभावविलक्षणत्वात् आत्मवत् इति अनुमानप्रयोगः। अज्ञानम् अनिवर्त्यम् अनादित्वे सति अभावविलक्षणत्वात् आत्मवत् इति अनुमानप्रयोगो वर्तते। आत्मनि अनादित्वं वर्तते, अभावविलक्षणत्वं च वर्तते, अतः आत्मनि हेतुर्वर्तते। आत्मा नित्यः नैव निवर्तते, तर्हि आत्मनि अनिवर्त्यत्वं वर्तते, साध्यम् अपि वर्तते। तर्हि यत्र आत्मनि अनादित्वे सति अभावविलक्षणत्वं तत्र अनिवर्त्यत्वम् इति व्याप्तिः आत्मनि मया गृहीता। इदानीम् अयं हेतुः अज्ञानेपि वर्तते। अज्ञानस्य अनादित्वं वर्तते, श्रुत्या बोधितम्। अज्ञानस्य अभावविलक्षणत्वं त्वया स्वीकृतं। तर्हि अज्ञाने अनादित्वे सति अभावविलक्षणत्वम् इति हेतुर्वर्तते। तर्हि अनिवर्त्यत्वं सिद्ध्यतु। एतदनुमानबलात् अज्ञानस्य अनिवर्त्यत्वं भवतु, तथा च असम्भवः इति। तत् पुनः पुनः न उच्यते, किन्तु असम्भवे पर्यवसानं। ज्ञाननिवर्त्यत्वघटितं लक्षणं न आगच्छति अनिवर्त्यत्वं सिद्ध्यति चेत् इति। अज्ञानम् अनिवर्त्यम् अनादित्वे सति अभावविलक्षणत्वात् आत्मवत् इति अनुमानप्रयोगः। तत्र समाधानं प्रथमतः उपाधिः आत्मत्वम् उपाधिः। पश्यन्तु, आत्मनि आत्मत्वं वर्तते, अज्ञाने आत्मत्वं नास्ति। दृष्टान्ते उपाधिर्वर्तते, पक्षे उपाधिर्नास्ति। अत्र पूर्वस्मिन् स्थले भावत्वस्य उपाधित्वं मया विस्तरेण निरूपितम्। एतद् आत्मत्वस्य उपाधित्वं भवन्तः स्वयमेव किञ्चित् आलोच्य कुर्वन्तु। तत्र हिंट एतावदेव। दृष्टान्ते आत्मत्वं वर्तते, पक्षे आत्मत्वं नास्ति। दृष्टान्ते साध्यं वर्तते, उपाधिः वर्तते, अतः दृष्टान्त अन्तर्भावेण साध्यव्यापकत्वं लभ्यते। पक्षे हेतुस्तु वर्तते, उपाधिर्नास्ति, अतः उपाधेः साधन अव्यापकत्वं पक्षान्तर्भावेण लभ्यते। इदं स्वयमेव भवन्तः चिन्तयन्तु। एतदुपरि एका शङ्का। आत्मत्वम् उपाधिरित्युक्तं, तर्हि आत्मत्वस्य साध्यव्यापकत्वं भवेत्। आत्मत्वस्य साध्यव्यापकत्वं भवेत् इत्युक्ते कोऽर्थः? यत्र यत्र साध्यं तत्र तत्र उपाधिरिति वक्तव्यं। भवद्भिः किं क्रियते? यत्र साध्यम् इत्युक्ते दृष्टान्तः स्वीक्रियते। यत्र साध्यम् आत्मत्वं कुत्र? आत्मनि। तत्र अनिवर्त्यत्वं वर्तते इति केवलं दृष्टान्तः भवद्भिः स्वीक्रियते, तत् सम्यक् न। यत्र यत्र साध्यं तत्र तत्र उपाधिः इति व्याप्तिः समीचीना चेदेव साध्यव्यापकत्वं लभ्यते खलु। तर्हि प्रकृते व्यभिचारं दर्शयामि इति पूर्वपक्षिणां तत्र मध्ये एका शङ्का। किमित्युक्ते अत्यन्ताभावे व्यभिचारः इति। यत्र यत्र साध्यं तत्र तत्र उपाधिः इति वक्तव्यम्। इत्युक्ते यत्र यत्र अनिवर्त्यत्वं तत्र तत्र आत्मत्वम् इति भवेत्। किन्तु अत्यन्ताभावे तथा नास्ति। अत्यन्ताभावे अनिवर्त्यत्वं वर्तते, आत्मत्वं नास्ति। तर्हि साध्यव्यापकत्वं भग्नं, साध्याव्याप्तिरागता। उपाधेः साध्यव्यापकत्वम् अपेक्षितम्। अस्य कोऽर्थः?
यत्र यत्र साध्यं तत्र तत्र उपाधिना भवितव्यम् इत्यर्थः। तर्हि साध्यम् अनिवर्त्यत्वम्। अहमेकं स्थलं प्रदर्शयामि, अत्यन्ताभावे अनिवर्त्यत्वं वर्तते, आत्मत्वं तु नास्ति। तर्हि कथम् आत्मत्वम् उपाधिः? आत्मत्वस्य साध्यव्यापकत्वमेव नागतं खलु इति एका शङ्का। समाधानं किं? भो, अत्यन्ताभावस्य अनिवर्त्यत्वं वर्तते इति केन पाठितम्? अत्यन्ताभावः अनिवर्त्यः इति केन अभिप्रायेण उच्यते? तदीय तार्किकमतरीत्या अत्यन्ताभावस्य नित्यत्वं स्यान्नाम, किन्तु अत्यन्ताभावः अधिकरणातिरिक्तो वा अधिकरणस्वरूपम् एव वा इति किञ्चित् वक्तव्यम्। अत्यन्ताभावः अधिकरणातिरिक्तो वा ब्रह्मभिन्नो वा इति। अधिकरणम् इत्युक्ते अन्तिमम् अधिकरणं ब्रह्म इति स्वीकृत्य गम्यते। अत्यन्ताभावः अधिकरणं वा अधिकरणातिरिक्तो वा, अधिकरणं वा इत्युक्ते अधिकरणस्वरूपो वा अधिकरणातिरिक्तो वा। यदि अत्यन्ताभावः अधिकरणातिरिक्तः तर्हि तस्य निवर्त्यत्वमेव, अनिवर्त्यत्वं न आगच्छति। यदि अत्यन्ताभावः अधिकरणस्वरूपः एव इत्युक्ते ब्रह्मैव, तर्हि तत्र उपाधिरपि आगच्छति, आत्मत्वम् अपि आयाति। अतः साध्यव्यापकत्वभङ्गो नास्ति। पुनः वदामि, यत्र यत्र साध्यं तत्र तत्र उपाधिः इति व्याप्तिः समीचीना चेत् उपाधेः साध्यव्यापकत्वम् आगच्छति। पूर्वपक्षिणा शङ्का क्रियते, अत्यन्ताभावस्य अनिवर्त्यत्वं वर्तते, आत्मत्वं तु नास्ति, तर्हि साध्यव्यापकत्वं कथम्? अहं तत्र विकल्पं करोमि। अत्यन्ताभावः अधिकरणातिरिक्तो वा अधिकरणस्वरूपमेव वा। अधिकरणातिरिक्तः अत्यन्ताभावः चेत् तस्य निवर्त्यत्वमेव वर्तते, अनिवर्त्यत्वं न वर्तते। यदि अत्यन्ताभावः अधिकरणस्वरूपः एव, तर्हि अधिकरणम् इत्युक्ते अन्तिमम् अधिकरणं ब्रह्मैव स्वीकर्तव्यं। तर्हि ब्रह्मरूपः अत्यन्ताभावः इत्युक्ते तत्र उपाधिरपि वर्तते, आत्मत्वम् अपि वर्तते। अतः कथमपि आचार्य, वायो रूपं नास्ति, तत्र वायो रूप अभावः अस्ति, तत्र तु रूपस्य अत्यंत अभावः एव। तत्र रूपस्य अत्यंत अभावः वायु अधिकरणस्य पृथक् किञ्चित् वस्तु अस्ति, निवर्त्य वस्तु। तदेव केषाञ्चित् दार्शनिकानां मते अत्यन्ताभावः अधिकरणरूपः, तार्किकाणां तथा मतं नास्ति। तार्किकाणां मते रूपाभावः अन्यः, वायुः अन्यः। प्राभाकरमीमांसकानां मते तु अत्यन्ताभावः अधिकरणमेव। अतः तत्र एतादृशः विकल्पः कर्तुं शक्यते, अधिकरणं वा अधिकरणातिरिक्तो वा। अधिकरणातिरिक्तः चेत् तस्य ब्रह्मभिन्नत्वात् निवर्त्यत्वमेव वर्तते, अनिवर्त्यत्वमिति न वक्तव्यं। यदि अधिकरणमेव तर्हि ब्रह्मरूपत्वमेव वर्तते चेत् आत्मत्वम् अस्ति एव। तर्हि यत्र आत्मरूपे अत्यन्ताभावे आत्मत्वं वर्तते, अनिवर्त्यत्वम् अपि वर्तते। अतः अत्यन्ताभावे व्यभिचारो भवति इति नैव वक्तव्यम् इति स्थितिः। पश्यन्तु, कुत्र अस्ति पङ्क्तिः? न च, एकक्षणं, न च आत्मवत् अनादेः अभावविलक्षणस्य अनिवर्त्यत्वं। पश्यन्तु, पङ्क्तिरेतादृशी वर्तते, अनुमानप्रयोगः स्वयम् अनुसन्धेयः। आत्मवत् अनादेः अभावविलक्षणस्य इति हेतुगर्भविशेषणम्, अनादित्वे सति अभावविलक्षणत्वात् इति। अनिवर्त्यत्वं साध्यं, पक्षः तु अस्माकम् अज्ञानम्, अज्ञानम् अनिवर्त्यम् अनादित्वे सति अभावविलक्षणत्वात् आत्मवत् इति। न च कुतः? आत्मत्वस्यैव उपाधित्वात्। तत्र आत्मत्वम् उपाधिः। मध्ये अवान्तरशङ्का, साध्यव्यापकत्वं नास्ति किल इति। न च अत्यन्ताभाव अन्योन्याभावयोः साध्याव्याप्तिः। साध्याव्याप्तिः इत्युक्ते साध्यव्यापकत्वभङ्गः। समाधानं किम्? अधिकरणातिरिक्तस्य अनिवर्त्यस्य अत्यन्ताभावादेः अनभ्युपगमात्। सः अत्यन्ताभावः अधिकरणातिरिक्तः चेत् तस्य अनिवर्त्यत्वम् अस्माभिः नाङ्गीक्रियते। यदि अधिकरणमेव तर्हि तत्र आत्मत्वं वर्तते एव इति स्वयमनुसन्धेयं पङ्क्तौ तन्नास्ति इति जातम्। एतद्विषये प्रकारान्तरेण पुनरपि साध्यव्यापकत्वभङ्गः क्रियते। नाम अनन्तरम् अन्यः विचारः आरभ्यते इति कृत्वा इदं किञ्चित् वेगेन उक्त्वा अद्य समापनीयमेव। न च तुच्छे साध्याव्याप्तिः इति।
एतावता किमुक्तम् अत्यन्ताभावे अनिवर्त्यत्वं वर्तते किन्तु आत्मत्वं नास्ति किल अतः अत्यन्ताभावे साध्यव्यापकत्वभङ्गो भवति इति उक्तं। तत्र अस्माभिः समाधानम् उक्तं विकल्पं कृत्वा दूषणं कृतम्। इतः परं वदति तुच्छे साध्याव्याप्तिः इत्युक्ते तुच्छस्य अनिवर्त्यत्वं वर्तते किन्तु आत्मत्वं तु नास्ति। तर्हि यत्र यत्र साध्यं तत्र तत्र उपाधिः इति व्याप्तिः समीचीना न। यत्र अनिवर्त्यत्वं कुत्र तुच्छे तत्र आत्मत्वं नास्ति। तर्हि तुच्छे साध्या व्याप्तिर्भवति खलु इति पुनरपि शङ्का। समाधानं किम् इति पश्यन्तु। एतदर्थं किञ्चित् दीपिका ज्ञानम् अपेक्षितम्। न च तुच्छे साध्याव्याप्तिः अभावविलक्षणत्वरूप साधनावच्छिन्न साध्यव्यापकत्वोपपत्तेः इति पङ्क्तिरस्ति। पश्यन्तु उपाधिश्चतुर्विधः इति तत्र तर्कसङ्ग्रह दीपिकायां भवन्तः विस्तरेण द्रष्टुम् अर्हन्ति। तत्र केवल साध्यव्यापकः साधनावच्छिन्न साध्यव्यापकः इत्यादि विभागाः सन्ति। प्रकृते तु अयम् उपाधिः कीदृशः इत्युक्ते केवल साध्यव्यापको न किन्तु साधनावच्छिन्न साध्यव्यापको वर्तते। साधनावच्छिन्न साध्यव्यापकः अयम् उपाधिः न तु इत्युक्ते आत्मत्वम् इति यः उपाधिः सः केवल साध्यव्यापको न साधनावच्छिन्न साध्यव्यापको वर्तते। इत्युक्ते व्याप्तेः स्वरूपं कथं वक्तव्यं? यत्र साध्यं तत्र उपाधिरिति न वक्तव्यं। यत्र साधनविशिष्ट साध्यं तत्र उपाधिः। साधनावच्छिन्न साध्यम् इत्युक्ते साधनविशिष्ट साध्यं। यत्र हेतुरपि अस्ति साध्यमपि अस्ति तत्र अयम् उपाधिर्भवति। तत्रैव क्लेशः अस्ति आचार्य, तत्रैव क्लेशः अस्ति साधन अवच्छिन्न साध्य व्यापकत्वं। तत्र साधन अस्ति किं? साधन अत्र अस्ति अनादित्वे सति अभाव विलक्षणत्वात्। एवं एवं अभाव विलक्षणत्वं तुच्छे नास्ति, तत्कारणात् एव आचार्यः कथन अभाव, हाँ, तो तुच्छे अभाव विलक्षणत्वं नास्ति, तदर्थं अभावे तुच्छस्य अंतर्भावः भवति न। पश्यन्तु नाम भवद्भिः विषयस्तु अवगतः। साधनावच्छिन्न साध्यं तुच्छे नास्ति तत्र उपाधिरपि नास्ति इत्येव खलु। हाँ, तर्हि तत्र प्रश्नः कः? प्रश्नः अस्ति तुच्छे कथम एवं भवति? साधन तत्र नास्ति, साधन अवच्छिन्न साध्यम अस्माकम् इष्टः। एवं एवं तत्र साधन अस्ति अनादित्वे सति अभाव विलक्षणत्वं। तुच्छे यतः अभाव विलक्षणत्वं नास्ति, एवं हाँ, मतलब तुच्छम अभावः अपि। सो अभाव विलक्षण न किन्तु सम्यक् मया अवगतं। तुच्छे अभाव वैलक्षण्यं नास्ति चेत् अभावत्वं वर्तते इति खलु। मम प्रश्नः आसीत् यदा वयम् अविद्यायाम् अभाव विलक्षणत्वं कथयामः तदा तुच्छ विलक्षणत्वम् अस्ति न वा? अभावपदे सम्यक् सम्यक् अविद्यायां तुच्छ विलक्षणत्वम् अस्ति न वा इति खलु प्रश्नः। तत्र अभाव पदार्थात् भाव अभाव विलक्षणम् अविद्या इति लक्षणं कृतं। तत्र अभावपदे तुच्छस्य अंतर्भवनं भवति न वा? नाम इदानीं पश्यन्तु आचार्यः, तुच्छं नाम कदाचिदपि सत्त्वेन प्रतीत्यनर्हम्। तर्हि इदं नाम डेफिनेशन् एव अन्यत् खलु। तत्र अभावत्वं वर्तताम्, तुच्छे अभावत्वं वर्तताम्, अभाववैलक्षण्यं न भवतु तदन्यत्। किन्तु तुच्छम् इति पदस्य प्रवृत्तिनिमित्तं किम्? अभावत्वं वर्तते इति कृत्वा तत् तुच्छम् इति उच्यते वा? कदाचिदपि कस्मिन्नपि उपाधौ सत्त्वेन न प्रतीयते इति कृत्वा तुच्छम् इति उच्यते वा? पदस्य प्रवृत्तिनिमित्तं चिन्तनीयं खलु। इदानीम् उदाहरणार्थं मया कदाचित् कस्यां कक्षायाम् उक्तमिति अधुना न स्मरामि, किन्तु श्रीरामः एव सीतापतिः इत्यपि व्यवह्रियते, दाशरथिः इत्यपि व्यवह्रियते, रघुनन्दनः इत्यपि व्यवह्रियते।
इदानीं रघुनन्दनत्वं सीतापतित्वं दाशरथित्वं रामत्वं तत्र सर्वं वर्तते, किन्तु पदानाम् अर्थस्तु विद्यते खलु। इदानीं तुच्छे अभावत्वं भवतु, अस्य अयम् अर्थो न यत् तुच्छम् इत्यस्य इति पदस्य अभावः इत्यर्थः। तुच्छमिति पदस्य तु स एव अर्थः अस्तु। तत् अहं न वदामि, तत् अहं न वदामि। अहं वदामि यत् अभावविलक्षणं यदा अविद्यायाः लक्षणं वयं कुर्मः, तदा अभावपदे तुच्छस्य अन्तर्भवनं भवति न वा? यदा वयं नाम वदामः नाम प्रश्नः कथम्, अविद्यायां तुच्छवैलक्षण्यमस्ति न वा इति। न अभाववैलक्षण्यमस्ति। अभावविलक्षणम् एव भवेत्, किन्तु अभावपदे प्राग् अभाव, अन्योन्य अभाव आदि अनिर्वचनीयाः पदार्थाः ये सन्ति तेषाम् अन्तर्भवनं भवेत्, किन्तु तुच्छस्य अपि अन्तर्भवनं भवेत् एव अभाववैलक्षण्यस्य इति लक्षणे अभावपदे। तदेव इदं तु मयापि प्रष्टव्यम्। इत्युक्ते अभावः पञ्चविधः इति इतः परं वक्तव्यं वा? प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावः, तुच्छञ्च इति वा? तुच्छस्य अन्तर्भवनं भवेत् एव, अन्यथा साधन अवच्छिन्न साध्य प्रयोगः यत् आचार्यैः कृतम् अत्र, तत्र तु तुच्छे अभाववैलक्षण्यं ते न स्वीकरोति, न स्वीकुर्वन्ति। तर्हि अभावत्वं तुच्छे अस्ति। न अस्तु, तुच्छे अभावत्वं भवतु, तेन किम्? प्रकृते कोऽपि दोषः भवति वा? दोष नहीं, यहाँ पे दोष कुछ नहीं है। मेरा बस इतना कहना था कि जब अभाव विलक्षण हम बोलते हैं कि अविद्या अभाव विलक्षण है, तो उसके एम्बिट में, अभाव पद के एम्बिट में सिर्फ प्राग अभाव, प्रध्वंस अभाव, अन्योन्य अभाव यही आते हैं, या तुच्छ भी आ जाता है? तुच्छ भी आ जाता है। अगर वो नहीं लेंगे तो फिर यहाँ पर हम लोग साधन अवच्छिन्न साध्य व्यापक नहीं, ऐसा कैसे बोलेंगे? ऐसा मतलब मुझे लगता है मया प्रश्नः गृहीतः, किन्तु इत्युक्ते तर्हि अत्यन्ताभावे तुच्छस्य अन्तर्भावः इति किमपि वक्तव्यं स्यात्। पृथक् अन्तर्भावः तु न कर्तव्यः इति मम भाति। पञ्चमः कोऽपि अभावः स्वीकर्तव्यः इति तु नैव चिन्तयति। अत्यंत अभाव, प्रध्वंस अभाव, चतुर्णाम अभावानां त्रिगुणात्मकत्वम् अस्ति। ते सर्वे त्रिगुणात्मकाः सन्ति, किन्तु तुच्छ पदार्थस्य त्रिगुणात्मकता अस्माभिः न स्वीकृता। इदं चिन्तनीयं, मयापि न चिन्तितम्, अनया दिशा मयापि न चिन्तितम्। अहं शास्त्रिणां कृते पृष्ट्वा एव वक्तुं शक्नोमि। अज्ञात्वा कथं वक्तुं शक्यते मया? मम महान् क्लेशः आसीत् अस्मिन् विषये, तदेव सम्यक्। मया अज्ञात्वा तु न वक्तुं शक्यते खलु किं कर्तव्यमिति। यत् ज्ञायते तदेव वक्तुं शक्यते। इदानीं प्रकृते किम् आगतमस्ति इत्युक्ते, तत्र केवलसाध्यव्यापकत्वं नास्ति चेदपि साधनावच्छिन्नसाध्यव्यापकत्वं वर्तते एव। अतः इदमपि नाम अज्ञानम् अनिवर्त्यम् इति यदनुमानं तदपि सोपाधिकत्वात् दुष्टमेव इति वर्तते। पश्यन्तु पङ्क्तिः कथम्। न च तुच्छे साध्याव्याप्तिः अभावविलक्षणत्वरूपसाधनावच्छिन्नसाध्यव्यापकत्वोपपत्तेः इति। एतावत्पर्यन्तम् अद्य अस्माभिः पठितं वर्तते। इतः परं किञ्च सादित्वम् अनादित्वं वा न निवर्त्यत्व अनिवर्त्यत्वयोः प्रयोजकम् इति अग्रिमः विचारः अस्ति। इतोपि प्रायः दिनत्रयेण वा इदं प्रकरणम् उपसंहर्तुं शक्यते इति भाति। तर्हि अधुना समापनं कुर्मः, अथवा कोऽपि प्रश्नः अस्ति वा? नास्ति आचार्य। एवं समापयामः। मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। भवतां प्रश्नाः मम लब्धाः सन्ति ईमेल् माध्यमेन। अहं पठितवान् अपि। केषाञ्चित् उत्तरम् अद्य वदामि इति चिन्तितं, किन्तु इदानीं समयो नास्ति, श्वः।
संस्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।